सर्वभूतानां स्वामीयं पयोस्यं गन्धकुङ्कुमा समर्पयामि नानाविधानि ॐ दुर्वायुकं समर्पयामि ॐ दूरां समर्पयामि दुर्वायुकं ॐ पुष्पं समर्पयामि ॐ गणपतिदेवताय नमः ॐ गणपतिं यदा कुङ्कुमार्चितेम् ॐ ओम समकाय नमः एकदन्ताय नमः विघ्नराजाय नमः कपिलाय नमः गतिकनिकाय नमः ओम लंबोदराय नमः ओम महाभवाय नमः ओम भास्कराय नमः ओम श्रीकुमाराय नमः सर्वविघ्ननाशकनाथ देवताभ्यो नमः ओम सर्वोपचार पूजन करिष्यामि वनस्पति रसोदिव्यं नानाविधं स्वागतम् आज्ञान सर्वदेवानां धूपोऽयं प्रतिगृह्णां धूपदीपान्तरं समर्पयामि साक्षात् दीपं दर्शयामि धूपदीपोऽयं प्रतिगृह्णां दीपं दर्शयामि इदं नैवेद्यं केది అంచుకొండ అల్లక్కడ రైట్ లేవు చెంచను ఉన్నది ఉన్నది పెట్టడం నేను మర్చిపోయాను ओम नैवेद्यं समर्पयामि प्रोक्षापुण्डरीकाक्षाय नमः वीक्षणं प्रोक्षणं चारणं च पुण्यमुद्रां नीलं ओम महामुद्रां दर्शयामि इदं नैवेद्यं स्वाहा ओम प्रोक्षापुण्डरीकाक्षाय नमः वीक्षणं प्रोक्षणं चारणं च पुण्यमुद्रां महामुद्रां दर्शयामि इदं नैवेद्यं समर्पयामि ओम पूर्वी भरी जगत्पूर्णावलिं तां पूर्णं समर्पयामि ओम नैवेद्यं स्वाहा ओम प्राणाय स्वाहा अपनाय स्वाम्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा कर्मदेवमार्जुन्यं सदा नमः ओम समुखं एकदं महाकाय मृगनाथं कपिलं गजङ्कं लंबोदरमाह्वानं भासन्तं